श्रीराम रक्षा स्तोत्रम् विनियोगः। अस्य श्रीराम रक्षा स्तोत्रमन्त्रस्य बुधकौशिक ऋषिः श्री सीतारामचन्द्रो देवता अनुष्टुप् छन्दः सीताशक्तिः श्रीमद्हनुमानकीलकम् श्रीरामचन्द्रप्रीत्यर्थे रामरक्षा स्तोत्र जपे पाठे विनियोगः। ध्यानम् ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थम् पीतं वासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभम् नानालङ्कारदीप्तं ददतमुरजटामण्डनं रामचन्द्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितम् सासीतोणधनुर्बाणापाणिं नक्तञ्चरान्तकम् स्वलीलया जगत्त्रातुम् आविर्भूतम् अजं विभुम् रामरक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदाम् शिरो मे राघवः पातु भालं दशरथात्मजा कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुति घ्राणं पादुमुखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशकारमुखः करौ सीतापतिः पातु हृदयं दामदग्नजित् मध्यं पादुखरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटी पातु सक्तनिहनमत्प्रभुः उरु रघुत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः पादो विभीषणः श्रीदा पादो रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमाचारणच्छद्मचारिणः न दृष्टमपि शस्ताक्षे रक्षितां रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो निलिप्यते पापे भुक्तिं मुक्तिं च विन्दति जगज्जयगेत्रमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामाकलवीक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनप्रभुः तरुणो रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तो तापसो ब्रह्मचारिणौ पुत्रो दशरथश्चेतो भ्रातरो रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठो शरधनुष्मतां रक्षाकुलनिहन्तारो त्रायतां नो रघुत्तमौ आत्मसज्जधनुषा विषस्पृशा वक्षया शुङ्गनिशङ्गशङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पति सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथानश्यः रामा पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो वली काकुत्सः पुरुषा पूर्णा कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपन्नित्यं मद्भक्तः श्रद्धान्वितः
अश्वमेधादिकं पुण्यं सप्राप्नोति निसंशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाभिर्दिव्येन ते संसारिणो नरा। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकरकस राम राम श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुति यस्य तं वन्दे रघुनन्दनं। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षसम् आरुह्य कविताशाखां वन्दे वाल्मीकोकिलाम्। आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरजटामण्डनं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं दात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासीतोणधनुर्बाणापाणिं नक्तं चरान्तकं स्वलीलया जगत्त्रातुम् आविर्भूतम् अजं विभुम् राम रक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजा कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुति घ्राणं पादुमखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशकारमुखः करो सीतापतिः पातु हृदयं दामदग्नजित् मध्यं पातु खरध्वंसी नाभिं जाम्बिवदाश्रयः
सुग्रीवे सह कटी पातु सक्तनिहनमत्प्रभुः उरुरघुत्तमा पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः पादो विभीषणः श्रीदा पादो रामोऽखिलं वपु एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमाचारणच्छद्मचारिणः न दृष्टमपि शस्ताक्षे रक्षितां रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो निलिप्यते पापे भुक्तिं मुक्तिं च विन्दति जगज्जयगेत्रमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामाकलवीक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनप्रभुः तरुणो रूपसम्पन्नो सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरौ फलमूलासिनो दान्तो तापसो ब्रह्मचारिणौ पुत्रो दशरथश्चेतो भ्रातरो रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठो सरधनुष्मतां रक्षाकुलनिहन्तारो त्रायतां नो रघुत्तमौ आत्मसज्जधनुषा विषस्पृशा वक्षया शुङ्गनिशङ्गशङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पति सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथानश्यः रामापातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो वली काकुत्सः पुरुषः पूर्णा कौशल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपन्नित्यं मद्भक्तः श्रद्धान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति निसंशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाभिर्दिव्येन ते संसारिणो नरा रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकरकस राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुति यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये
कूजन्तं राम रामेति मधुरं मधुराक्षसम् आरुह्य कविताशाखां वन्दे वाल्मीकोकिलाम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् तर्जनं यमदूतानां राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमो रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरजटामण्डनं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं धात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासीतोणधनुर्बाणापाणिं नक्तं चरान्तकं स्वलीलया जगत्त्रातुम् आविर्भूतम् अजं विभुम् राम रक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजा कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुति घ्राणं पादुमखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशकारमुखः करो सीतापतिः पातु हृदयं दामदग्नजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटी पातु सक्तनिहनमत्प्रभुः उरु रघुत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः पादो विभीषणः श्रीदा पादो रामोऽखिलं वपु एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमाचारणच्छद्मचारिणः न दृष्टमपि शस्ताक्षे रक्षितां रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो निलिप्यते पापे भुक्तिं मुक्तिं च विन्दति जगज्जयगेत्रमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामाकलवीक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनप्रभुः तरुणो रूपसम्पन्नो सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरौ फलमूलासिनो दान्तो तापसो ब्रह्मचारिणौ पुत्रो दशरथश्चेतो भ्रातरो रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठो सरधनुष्मतां रक्षाकुलनिहन्तारो त्रायतां नो रघुत्तमौ आत्मसज्जधनुषा विषस्पृशा वक्षया शुङ्गनिशङ्गशङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पति सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा
गच्छन्मनोरथानस्य रामापातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो वली काकुत्सः पुरुषः पूर्णा कौशल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपन् नित्यं मद्भक्तः श्रद्धान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति निसंशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाभिर्दिव्येन ते संसारिणो नरा रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकरकस राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुति यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षसम् आरुह्य कविताशाखां वन्दे वाल्मीकोकिलाम् आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचलचमो रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरजटामण्डनं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं धात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासीतोणधनुर्बाणा पाणिं नक्तं चरान्तकं स्वलीलया जगत्त्रातुम् आविर्भूतम् अजं विभुम् राम रक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजा
कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुति घ्राणं पादुमगत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कंठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशकारमुखः करो सीतापतिः पातु हृदयं दामदग्नजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटी पातु सक्तनिहनमत्प्रभुः उरु रघुत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः पादो विभीषणः श्रीदा पादो रामोऽखिलं वपु एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमाचारणच्छद्मचारिणः न दृष्टमपि शस्ताक्षे रक्षितां रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो निलिप्यते पापे भुक्तिं मुक्तिं च विन्दति जगज्जयगेत्रमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामाकलवीक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनप्रभुः तरुणो रूपसम्पन्नो सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरौ फलमूलासिनो दान्तो तापसो ब्रह्मचारिणौ पुत्रो दशरथश्चेतो भ्रातरो रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठो सरधनुष्मताम् रक्षाकुलनिहन्तारो त्रायतां नो रघुत्तमौ आत्मसज्जधनुषा विषस्पृशा वक्षया शुङ्गनिशङ्गशङ्गिनौ रक्षणाय मम रामलक्ष्मणा वक्रतः पति सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथानश्यः रामापातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो वली काकुत्सः पुरुषः पूर्णा कौशल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपन्नित्यं मद्भक्तः श्रद्धान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति निसंशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाभिर्दिव्येन ते संसारिणो नरा रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकरकस राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुति यस्य तं वन्दे रघुनन्दनं
लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षसम् आरुह्य कविताशाखां वन्दे वाल्मीकोकिलाम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरजटामण्डनं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं धात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासीतोणधनुर्बाणापाणिं नक्तं चरान्तकं स्वलीलया जगत्त्रातुम् आविर्भूतम् अजं विभुम् राम रक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजा कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुति घ्राणं पादुमखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशकारमुखः करो सीतापतिः पातु हृदयं दामदग्नजित् मध्यं पातु खरध्वंसी नाभिं जाम्बुवदाश्रयः सुग्रीवेशः कटी पातु सक्तनिहनमत्प्रभुः उरुरघुत्तमा पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः पादो विभीषणः श्रीदा पादो रामोऽखिलं वपु एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमाचारणच्छद्मचारिणः न दृष्टमपि शस्ताक्षे रक्षितां रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो निलिप्यते पापे भुक्तिं मुक्तिं च विन्दति जगज्जयगेत्रमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामाकलवीक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनप्रभुः तरुणो रूपसम्पन्नो सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरौ फलमूलासिनो दान्तो तापसो ब्रह्मचारिणौ
पुत्रो दशरथश्चेतो भ्रातरो रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठो सरधनुष्मताम् रक्षाकुलनिहन्तारो त्रायतां नो रघुत्तमौ आत्मसज्जधनुषा विषस्पृशा वक्षया शुङ्गनिशङ्गशङ्गिनौ रक्षणाय मम रामलक्ष्मणा वक्रतः पति सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथानश्यः रामापातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो वली काकुत्सः पुरुषा पूर्णा कौशल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपन् नित्यं मद्भक्तः श्रद्धान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति निसंशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाभिर्दिव्येन ते संसारिणो नरा रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकरकस राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुति यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षसम् आरुह्य कविताशाखां वन्दे वाल्मीकोकिलाम् आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमो रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरजटामण्डनं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसा महापातकनाशनं
धात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासीतोणधनुर्बाणापाणिं नक्ताञ्चरान्तकं स्वलीलया जगत्त्रातुम् आविर्भूतम् अजं विभुं रामरक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजा कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुति घ्राणं पादुमखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशकारमुखः करो सीतापतिः पातु हृदयं दामदग्नजित् मध्यं पादुखरध्वंसी नाभिं जाम्बिवदाश्रयः सुग्रीवेशः कटी पातु सक्तनिहनमत्प्रभुः उरु रघुत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः पादो विभीषणः श्रीदा पादो रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमाचारणच्छद्मचारिणः न दृष्टमपि शस्ताक्षे रक्षितां रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो निलिप्यते पापै भुक्तिं मुक्तिं च विन्दति जगज्जयगेत्रमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामाकलविक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनप्रभुः तरुणो रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तो तापसो ब्रह्मचारिणौ पुत्रो दशरथश्चेतो भ्रातरो रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठो सरधनुष्मतां रक्षाकुलनिहन्तारो त्रायतां नो रघुत्तमौ आत्मसज्जधनुषा विषस्पृशा वक्षया शुङ्गनिशङ्गशङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पति सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथानश्यः रामापातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो वली काकुत्सः पुरुषः पूर्णा कौशल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपन्नित्यं मद्भक्तः श्रद्धान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति निसंशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाभिर्दिव्येन ते संसारिणो नरा रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकरकस राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि
श्रीरामचन्द्रचरणौ शिरसा नमामि। श्रीरामचन्द्रचरणौ शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः, स्वामी रामो मत्सखा रामचन्द्रः, सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा, पुरतो मारुति यस्य तं वन्दे रघुनन्दनं। लोकाभिरामं रणरङ्गधीरं, राजीवनेत्रं रघुवंशनाथं, कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं, जितेन्द्रियं बुद्धिमतां वरिष्ठं, वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षसम्, आरुह्य कविताशाखां वन्दे वाल्मीकोकिलाम्। आपदापहर्तारं दातारं सर्वसम्पदां, लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां, तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राजमणिः सदा विजयते, रामं रमेशं भजे। रामेणाभिहता निशाचरचमो, रामाय तस्मै नमः। रामानास्ति परायणं परतरं, रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे, भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे, सहस्रनाम तत्तुल्यं राम नाम वरानने।